गुरुभ्यो नमः। हरिः ओं। नेत्राज्ञः ईश्वराय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविंदाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षिताय नमः, नरसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तु भूतपिशाचाः ये ते बालकाः ये ते श्यामविरोधेन ब्रह्मकर्मसमारभेते तु ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मा भोज्यतिरसमृतं ब्रह्मभोर्भुवस्सुरम् श्रीभगवदाग्नेय भगवद्गीतां सुरेशोभने द्वितीयमुहूर्ते श्रीमहाविष्णोराग्नेय प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चान्द्रमानेन श्रीप्लवनामसंवत्सरे शुभपक्षे शुभचितौ शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषणविशिष्टायाम् अस्यां शुभजितोस्थितमानस्य गोत्रस्मस्य गौतमसगोत्रस्य गोपालाचार्यस्य याज्ञनन्दस्य ब्राह्मणेन दशकुटुम्बानां गौतमसगोत्रस्य मणिरामाचार्यस्य लक्ष्मीनरसिंहानन्दस्य दशकुटुम्बानां गौतमसगोत्रस्य कृष्णमाचार्यस्य सूर्यमणिनन्दस्य ऐश्वर्यानन्दस्य हेमन्तनन्दस्य दशकुटुम्बानां ब्रह्मनिष्पत्रस्य अमरदीपनन्दस्य कल्याणनन्दस्य अक्षितलक्ष्मीनन्दस्य ऋतिकानन्दस्य सहकुटुम्बानां सनातनगोत्रस्य अशोकचार्यनन्दस्य लक्ष्मीबाईनन्दस्य सन्तोषकुमारनन्दस्य नवज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियानन्दस्य स्वातिनन्दस्य सहकुटुम्बानां उपनीलगोत्रस्य अशोकयादवनन्दस्य रूपनिनन्दस्य कौशिकनन्दस्य तुरल्यादनन्दस्य सहकुटुम्बानां सुवर्णगोत्रस्य इंद्रमूर्तिनन्दस्य विशालनन्दस्य सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटरमणानन्दं श्रीदेवीनं साईमनस्कनं साईमनोजनं सहकुटुम्बानां श्रीरत्नगोत्रस्य नारायणनन्दस्य अन्नपूर्णं सुशङ्करं कृष्णसेनं सहकुटुम्बानां पालकुलगोत्रस्य कृष्णरेड्डं च उमानन्दस्य साईप्रीतमरेड्डं सहकुटुम्बानां इरकिनोलगोत्रस्य शरत्चन्द्ररेड्डं सुप्रियानन्दस्य विवेकानन्दस्य भगवानरेड्डं शोभनं सहकुटुम्बानां अर्जुनगोत्रस्य हर्षवर्धनरेड्डस्य मनीषानन्दस्य नरसिंहरेड्डस्य इंदुमतीनन्दस्य सहकुटुम्बानां सांख्यानगोत्रस्य श्रीशैलनन्दस्य विजयलक्ष्मणनन्दस्य श्रीकान्तनन्दस्य अनुषानन्दस्य वर्णिकानन्दस्य श्रीनाथनन्दस्य स्रवन्तनन्दस्य सहस्रनन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहनन्दस्य सोनीनन्दस्य विकासनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां चरकनगोत्रस्य महिपालरेड्डस्य मञ्जुलानन्दस्य यशवन्तरेड्डिनन्दस्य कवितानन्दस्य सहकुटुम्बानां सवरसेनगोत्रस्य मनोचरणनन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालाजीवेङ्कटनन्दस्य सहकुटुम्बानां दामेलगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां वनस्य गोत्रस्य वंशीकृष्णनन्दस्य हेमदनं सहकुटुम्बानां वैद्युतिमहर्षोत्रस्य विजयकुमारनन्दस्य कल्याणनन्दस्य विष्णुवर्णिकानन्दस्य युवनसूर्यानं सहकुटुम्बानां विप्रचक्रपत्रस्य विकासनन्दस्य पावनीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवनं सहकुटुम्बानां नक्षत्रपत्रस्य भानुशङ्करनारायणनन्दस्य अनितानारायणनन्दस्य रविआनन्दनारायणनन्दस्य निशानारायणं सहकुटुम्बानां निगुडपालगोत्रस्य मल्लेशनन्दस्य नागमणिनन्दस्य परमेश्वरनन्दस्य साहित्यानन्दस्य माधवनं सहकुटुम्बानां विपल्लभद्रस्य नागवेङ्कटसन्दीपनन्दस्य मौनिकानन्दस्य ज्ञानजितेन्द्रानन्दस्य वेङ्कटरमणनन्दस्य श्यामलानन्दस्य सहकुटुम्बानां क्षणकुलगोत्रस्य नरेशनन्दस्य नागराणीनन्दस्य महेश्वरनन्दस्य अर्चकनन्दस्य मन्नेट्नन्दस्य मनम्मानन्दस्य सहकुटुम्बानां पैडिपालगोत्रस्य बाबूरामनन्दस्य शिवकुमारनन्दस्य कृष्णकरणनन्दस्य विनयकार्तिकनन्दस्य दीप्तिमाधुरनन्दस्य कियानन्दस्य रोहितानन्दस्य सहकुटुम्बानां पशुपनेलगोत्र सत्यानन्द चन्द्रकरानन्दस्य नवीनकुमारन् सुनीतानन्द सहर्षन् दक्षिणानन्द सहकुटुम्बानां व्यालगोत्रस्य
మోహన్ రెడ్డి నందిస్య వాణి నందిస్య ఋషికేశ్ రెడ్డి సహకుటుంబానం చెరుకునల్లభద్రస్య వేణుగోపాల్ రెడ్డి నందిస్య ఉమాదేవి నందిస్య హర్షవర్ధన్ రెడ్డి నందిస్య హరివర్ధన్ రెడ్డి నందిస్య సహకుటుంబానం పశుపతిగోత్రస్య శివప్రసాద్ నందిస్య స్వాతి నందిస్య సౌరతేజ నందిస్య సుబ్బారావు నందిస్య వెంకటరమణ నందిస్య సహకుటుంబానం భారద్వాజగోత్రస్య హరిరామ్ నందిస్య శేషు నందిస్య వెంకట శ్రీకాంత్ నందిస్య సహకుటుంబానం కౌండిన్యగోత్రస్య నరేంద్ర నందిస్య అనిదాన శిశుధర సతీశ్వర నందిస్య ఆదిత్యగం కృతికా నందిస్య వినయకుమార్ నందిస్య అవంతికానంద సహకుటుంబానం కౌండిన్యగోత్రస్య శ్రీధర్ నందిస్య రాధికా నందిస్య సౌమ్యానందిస్య విజయసాయిగౌండందిస్య శ్రావ్యానంద సహకుటుంబానం కౌండిన్యగోత్రస్య నాగభూషణగౌండందిస్య స్వరూపిణందిస్య సాయి తేజగౌండందిస్య సంగీతానందిస్య సహకుటుంబానం జగదాభరణగోత్రస్య వెంకటరమణమూర్తి నందిస్య రుణానందిస్య ఫల్గుని నంది సహకుటుంబానం రామానుజోత్ సందీప్ నందిస్య శ్రావణి నందిస్య శ్రేయాంసానం సహకుటుంబానం పార్శ్వంద బ్రహ్మర్షిగోత్రస్య నాగరాజ నందిస్య శ్రీలత నందిస్య శివకుమారన్ సాకాంక్షనం సహకుటుంబం రవికులగోత్రస్య చంద్రమౌళి నందిస్య బహుళదేవి నందిస్య పృథ్వీ నందిస్య పుష్పం నిర్వీణం సహకుటుంబానం నాగశ్రీగోత్రస్య శాంతిస్వరూపాత్ర నందిస్య ప్రవాలి నందిస్య యాన్నం సహకుటుంబానం విజయనగరగోత్రస్య ఈశ్వరం సత్యవతి నందిస్య లోకేష్ అంతానంత గురుచరణ నందిస్య మిహిరం కిశోరం శ్రీలత నందిస్య నిఖిలం నిఖితం గాంధీ నందిస్య నీతు నందిస్య నితీశ్వరం సహకుటుంబానం ఆత్రేయగోత్రస్య సూర్యనారాయణమూర్తిం గరుడశనం సహకుటుంబానం కౌండిన్యగోత్రస్య కనకరాజునందిస్య సీతానందిస్య ఋత్వికం సరక్షితనం సహకుటుంబానం ఉప్పునగోత్రస్య శివశంకర్ రెడ్డి నందిస్య జ్యోష్ఠనం సయిష్టానం సవినమం సహకుటుంబం తిలకరగోత్రస్య ఓంకుమార్ నందిస్య పద్మావతి కిరణ్మనం సహనునం సహకుటుంబానం వశిష్ఠ మహర్షిగోత్రస్య కిరణ్ కుమార్ నందిస్య ప్రియాంక నందిస్య ఇక్షితానందిస్య జయరామునం సహకుటుంబానం దక్షిణ మహామునిగోత్రస్య శంకర్ నందిస్య లక్ష్మీదేవి నందిస్య మనోహర్ నందిస్య భానుతేజ నందిస్య మిహిరా నందిస్య గౌతమ్ నందిస్య సహకుటుంబానం మార్కండేయగోత్రస్య అశ్వరాన్ సువర్ణం సంహితనం చరితనం సహకుటుంబానం వాద్యురసగోత్రస్య సాంబశివదీపకాంత శిరజనం శ్రావ్యం శుద్ధిగంత ప్రభాదేవనం సహకుటుంబానం వశిష్ఠ మహర్షిగోత్రస్య సాయిదినేష్ నందిస్య శ్రావణనం శ్రీహన్నం సహకుటుంబానం మార్కండేయగోత్రస్య రామ్మోహన్ రావు నందిస్య రేణుకా నందిస్య సాయి ప్రీక్ష నందిస్య దీపినం సహకుటుంబం చింతపడగోత్ర సంతోష్ కుమార్ నందిస్య రజిత నందిస్య వెంకటమ్మనం సహకుటుంబానం గౌతమశివోత్రస్య పట్టాభిరామాచరణ నందిస్య మాధవనం సహకుటుంబానం బాలవశోత్రస్య రవిచంద్ర నందిస్య రామానీలనం సహకుటుంబానం ఆత్రేయగోత్రస్య ఏముంత్రనందిస్య లక్ష్మీ దివ్యానందిస్య లక్ష్మీ ప్రఖ్యానం సహకుటుంబానం నిర్దులగోత్రస్య రవీంద్రనాథన్ సుభాషణం నిహారకరణందిస్య కార్తీకరణందిస్య రామసుబ్బారెడ్డి నాగలక్షణం సహకుటుంబానం కశ్యపరిగోత్రస్య అనుజం సవిషణం సహకుటుంబానం కశ్యపరిగోత్రస్య ప్రవీణ్ కుమార్ నందిస్య మానస సత్యకాంత మానసనం సహకుటుంబానం నిత్యం బయటగోత్రస్య సరోజినీబాయి నందిస్య భాగ్య నందిస్య శ్రీనివాసనం కవితనం సిద్ధార్థనం సహస్రనం సహకుటుంబానం సంవర్గోత్రస్య ఇందిరాబాయి నందిస్య మోహన్ శివకుమార్ శుద్ధీనం అభిషేకం సహకుటుంబానం పులిగోత్రస్య రాజేంద్రన్ నిర్మలం నితీశం రణేశం సహకుటుంబానం పురసాలగోత్రస్య అభిషేకం రేణుకా నందిస్య చిత్రం వేయాంశం సహకుటుంబానం భారద్వాజగోత్రస్య తత్తుషానాన్ని సమానాన్ని వినాయకం సహకుటుంబానం మార్కండేయగోత్రస్య శ్రీకాంతనందిస్య మహేశ్వరనందిస్య క్షిత్రం మారుషం సహకుటుంబానం సౌరగోత్రస్య విశ్వనాథ ప్రతాప్ కేవలం సదానం శ్రేయాంశ దీక్షాదనం సహకుటుంబానం పశుపులేణగోత్రస్య అశోక్ కుమార్ రామ్ శారదనం హరీశం స విక్టోరియన్ దియనం సిద్ధనం సహకుటుంబానం పాండురగోత్రస్య బాలకృష్ణానందిస్య మంజురానం నివేదనం తేజస్వినందిస్య మేధస్వినం దేవాంశం సహకుటుంబానం పశుపులేణగోత్రస్య అశోక్ కుమార్ రామ్ శారదనందిస్య హరీష్టానందిస్య విక్టోరియానంద దియానం సిద్ధనం సహకుటుంబానం వడగ్రక్షత్ర సత్యవతి దేవనందిస్య ఫణికుమార్ రామ్ శ్రీగౌరినందిస్య నిష్కానందిస్య అర్జునందిస్య పారసాదనందిస్య శ్రీరామనం సహకుటుంబానం తోగర్లగోత్రస్య దయానందనందిస్య వరలక్ష్మణందిస్య వాణి సునందానందిస్య నాగరాజు యాదవం సహకుటుంబానం కులమాలగోత్రస్య రోషన్నందిస్య ఇందునందిస్య అక్షితానందిస్య నిష్ఠానం సహకుటుంబానం కన్నుగులగోత్రస్య
साईकिरणस्य प्रतिभानं षण्मुखनन्दनं जयकुडुम्बानं भूतरभद्रस्य नरसिंहनस्य विजयलक्ष्मण श्रीकान्तचन्द्र शेखररामस्य लतानं जयकुडुम्बानं भूतरभद्रस्य गीतश्रीनामस्य राजुनामस्य चन्द्रहासनामस्य पुनर्रामेण जयकुडुम्बानं जगन्नाथस्य शङ्कररामस्य शोभारानं शिवकुमाररामस्य राधिकानामस्य गायत्रीनामस्य महेशं प्रियानं जयकुडुम्बानं कौण्डिन्यपदस्य जयराम गौणस्य रानीनामस्य रविकुमाररामस्य निकितानामस्य हर्षवर्धनं जयकुडुं चन्द्रबालवत्रस्य हरिप्रसादेन जितेन्द्रप्रसाद विनीतप्रसादेन जयकुडुम्बानं परशुरामवत्रस्य जयकुमाररामस्य लतादेवीनामस्य रुद्रनामस्य हरिनं जयकुडुम्बानं कौण्डिन्यपदस्य वासुकौनामस्य काव्यानामस्य प्रणमीनामस्य हेश्वरं जयकुडुम्बानं आरुट्लपत्रस्य हनुमन्तरामस्य लक्ष्मीनामस्य पार्थानामस्य स्वातीनामस्य रुक्मिणीनामस्य आदित्यानं जयकुडुम्बानं सनातनवत्रस्य रघुचारिणामस्य लावण्यामस्य दीपकान्यस्य पवनामस्य सिन्धुचरणं जयकुडुम्बानं सनातनवत्रस्य लोकाश्रणामस्य रुणामस्य वेन्दनानामस्य देयम्मानं जयकुडुम्बानं पुनर्नलवत्रस्य कोटीश्वरानं शेषकुमारनामस्य वेङ्कटसायिनामस्य अच्युतानं जयकुडुम्बानं कार्यकर्त्रस्य संध्याराणीनामस्य रविनामस्य भास्करनामस्य जयकुडुम्बानं पालकैवत्रस्य सोमयानामस्य रूपादेवीनां शरणं नितिशनं जयकुडुम्बानं शोभद्रस्य साईकिरणस्य हेमरतनं शैलजानस्य पद्मनं जयकुडुम्बानं मधुरपालवत्र सुधाकरणं सर्वजनस्य वंशीकृष्णं हरिदिकं स्वराकेवलं मयूखानं जयकुडुम्बानं टङ्कुटोरिगोत्रस्य वरुणकुमारेणं दुष्मान् तन्मिहानं मदन मोहन रेड्डं पूलक्षदेवनं जयकुडुम्बानं कौण्डिन्यवत्रस्य धनचक्रं गौणस्य राजेश्वरणस्य हर्षवर्धन गौणस्य जयकुडुम्बानं सनातनवत्रस्य सिद्धार्थनामस्य प्रियदर्शनस्य शोभारणं जयकुडुम्बानं मोदनवलभद्रस्य रामगोपाल रेड्डस्य श्रावणनामस्य गोवर्धन रेड्डं विजयलक्ष्मण जयकुडुम्बानं मार्कण्डेयगोत्रस्य वेणुगोपालनामस्य वाणेश्वरनामस्य विनीतनामस्य प्रत्युषणं जयकुडुम्बानं कुमलवत्रस्य अच्युतरेड्डनामस्य पद्मनामस्य राधेश्वरीनामस्य नम्रतानं जयकुडुम्बानं बेदवारवत्रस्य रविशङ्करनामस्य रजनीनामस्य महेश्वरनामस्य विजयलक्ष्मण जयकुडुम्बानं षष्ठपत्रस्य विश्वनाथ रवीन्द्रनामस्य निर्माणं अभियत्नं जयकुडुम्बानं भारतवत्रस्य मधुनारायण निखिलानं जयकुडुम्बानं काश्मीरवत्रस्य रमादेवीनामस्य मनोजनं सूर्यरावणं जयकुडुम्बानं कौण्डिन्यपत्रस्य श्रीहरिहर भास्कर पल्लम राजशर्मानामस्य मीनाक्षी देवीनामस्य तेजस्विनं जयकुडुम्बानं टङ्कुटोरपत्रस्य संतोष रेड्डीनामस्य शस्त्रनामस्य आंजनेय रेड्डं रजतरेड्डं जयकुडुम्बानं कौण्डिन्यपत्रस्य वासुनां दीपं दक्षिणं देवांशोनामस्य दक्षिणं जयवित्रनं जयकुडुम्बानं मुनगोलवत्रस्य वीरप्रवीणरेड्डी चैतन्यनामस्य आरष्ट निर्वाणं जयकुडुम्बानं शौवत्र संजयकुमार शल्लानं सूर्यकुमारनामस्य कार्तिकेयनं जयकुडुम्बानं नागेन्द्र महाराष्ट्रस्य रंजितकुमारनामस्य मनीषानामस्य रेणुकानामस्य धीरनामस्य जोगनामस्य गौतम कुमारन जयकुडुम्बानं गौतमसूत्रस्य भानुकुमारन सौजन्यानस्य वेंकटनागरदेशनं जयकुडुम्बानं सूर्यकुलपत्रस्य राजेन्द्रनामस्य सुरेखानामस्य शिवरामस्य शबसनस्य बालाजीप्रसादं कलावदनं जयकुडुम्बानं धनञ्जयगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनामस्य वाणीनामस्य सृजनवर्मनामस्य लक्ष्मीशक्तिनामस्य जयानामस्य ऋषीनां जयकुडुम्बानं वशिष्ठगोत्रस्य वेङ्कटसमरशिवं धियानं अर्जुनं जयकुडुम्बानं श्रीवत्सगोत्रस्य जगन्मोहनरावनामस्य भावनं साईमानसनामस्य भारतेनं जयकुडुम्बानं राजनगोत्रस्य श्रीकल्याणं सुधानं श्रीवैष्णवं जयकुडुम्बानं रेणुगोत्रस्य अश्विन रेड्डीनामस्य पावनीनामस्य टीनारेड्डं धियान श्रीडं जयकुडुम्बानं बेदरवत्रस्य राकेशनं जयकुडुम्बानं कोणवत्रस्य दुर्गाप्रसन्न सुब्बलक्ष्मी वेङ्कटसाईकुमाररामस्य श्यामका गौरीप्रियनं जयकुडुम्बानं सुवर्णगोत्रस्य अग्निमित्रां श्रुतिं महालक्ष्मीं ज्ञानेश्वर दत्तमानं जयकुडुम्बानं परिगोत्रस्य रविकुमाररामस्य बपीतानामस्य गुणार्जनं वर्धनं जयकुडुम्बानं परिगोत्रस्य अनिलकुमाररामस्य सत्यस्वप्नानामस्य सुदीक्षानामस्य सुवंशिकानामस्य चन्द्रकलानं जयकुडुम्बानं चौकुलगोत्रस्य मोहन रेड्डीनामस्य श्रीराणीतं श्रीकृष्णराजरेड्डं जयकुडुम्बानं कमलगोत्रस्य
రంగేకోణందిస్య మంగమ్మనం సైరంగుణం దర్శనం సహగం చించట్లకోదస్య వెంకటపురుషరం కార్తీకులందిస్య వల్లిమానందిస్య మహాలక్ష్మి సాయితృత్యం శ్రీణ సత్యవదనం సహకుటుంబానం काप्रवणवद्रस्य राजेनान्यस्य नन्दमानान्यस्य कृष्णानान्यस्य गङ्गावन्दनं श्रीकान्तनान्यस्य मुरळीनान्यस्य वसनान्यस्य ब्रह्माणामि अजिरामवद्रस्य राधाकृष्णं च अमृतानन्द दीपकनान्यस्य वैशरिणां वेङ्कटरामं लीलानन्द ब्रह्माणं वसुरेडिवद्रस्य श्रीकान्तनान्यस्य ममतानान्यस्य श्रेयानान्यस्य मुकुन्दमनुराधानं सहकुटुम्बानां कौंडिन्यवद्रस्य श्रीनिवासराजुनाम्यस्य कृष्णकुमारिनाम्यस्य ऋषिकेशनाम्यस्य श्रीलक्ष्मीनाम्यस्य नवीनाम्यस्य अवयग्निनां सहकुटुम्बानां भारतीयरोधस्य पुल्लयनाम्यस्य हेमन्तसिद्धार्थसैन्द्रानाम्यस्य भार्गवनाम्यस्य चारहसन्तुरसिद्धनं सहकुटुम्बानां कौंडिन्यवद्रस्य श्रीधरगौणाम्यस्य रचितानाम्यस्य हर्षवर्धनाम्यस्य परिणयनं सहकुटुम्बानां येसुलोदस्य प्रभाकरणाम्यस्य वाणिश्रणाम्यस्य नागेश्वरेणं सहकुटुम्बानां कौण्डिन्यमुनिवद्रस्य नित्यमहंसमित्रं लक्ष्मीवदनं च केतनाम्यस्य वेदानां सारथ्यानां सहकुटुम्बानां पुलिगोलवद्रस्य दोड्ल वेङ्कटेश्वरनाम्यस्य वेङ्कटरत्नान्यस्य रमेशं सहकुटुम्बानां सनातनवद्रस्य श्रीनिवासनाम्यस्य पूर्णिमानाम्यस्य राहुलनाम्यस्य रमेशनां सहकुटुम्बानां बलचक्रवद्रस्य वेङ्कटेश्वरनाम्यस्य लक्ष्मीनाम्यस्य वेङ्कटसाहित्यनां सहकुटुम्बानां मुरकुलवद्रस्य विजयकुमारनाम्यस्य नागलक्ष्मी सन्तोषकुमारनाम्यस्य अनुषानाम्यस्य साननं श्रेयानं साईकिरणं राजेश्वरनं सहकुटुम्बानां कुण्टकुलवद्रस्य नागराजनाम्यस्य कृष्णावेणं विनीतनं दक्षितं रत्नमानं सहकुटुम्बानां गिरिराजवद्रस्य श्रीनिवासनं धनलक्ष्मीनाम्यस्य आदित्यनाम्यस्य पार्थसारथनं सहकुटुम्बानां कौंडिन्यवद्रस्य सुनीलनाम्यस्य श्रीकारणं धीरजनं हञ्जनानं सहकुटुम्बानां रत्नचोदस्य विजयगोपालं च लक्ष्मीकुमारं शरत्सुन्दरां च राजनसिद्धं निजेन्द्रानं सहकुटुम्बानां हरीशधरवद्रस्य नागाभूषणं च ललितानं च वीरेन्द्रं च समाश्रमाश्रितान्यस्य अनिष्टान्यस्य आद्यानाम्यस्य यांशं सहकुटुम्बानां एकभद्रस्य कुमारबाबुनाम्यस्य प्रशान्तविजयकुमारं च वेङ्कटरमणं च आनन्दमनं सहकुटुम्बानां संगमभद्रस्य मधुसूदनाम्यस्य पद्मावतनाम्यस्य हरिप्रसादनाम्यस्य मन्दिरानाम्यस्य गगनं चन्द्रवसनं देवसनं सहकुटुम्बानां पैडिपालवद्रस्य मरेन्द्रलिङ्गनाम्यस्य विजयभास्करनाम्यस्य हरिप्रियाणां च तन्वीरेण्णं च मन्वीरेण्णं सहकुटुम्बानां मीनचक्रवद्रस्य किरणकुमारनाम्यस्य माधवेन चिन्मयं च लिङ्गनं च भद्राणां सहकुटुम्बानां बालकालवद्रस्य लिंगम नाम्यस्य लावण्यसुन्दरं च मणिहासनं सहकुटुम्बानां चण्डीश्वरवद्रस्य विवेकानन्दनाम्यस्य लीलावद्राम्यस्य विक्रान्तनाम्यस्य भद्रनाम्यस्य मनस्विनाम्यस्य सहकुटुम्बानां वेणुलवद्रस्य माधवनं सहकुटुम्बानां तराडिवद्रस्य शेखरं च ललितं तीक्ष्णं सहकुटुम्बानां कपिलमाश्वद्रस्य राजेश्वरं च पुष्पनाम्यस्य अभिषेकं श्रुतिप्रियानं सहकुटुम्बानां मात्रेवद्रस्य वेङ्कटगोपालक्ष्मं सत्यवरानं वेङ्कटरचित्रां च परां विजयहरिप्रियाणं सहकुटुम्बानां मार्कण्डेयवद्रस्य श्रीनिवासनाम्यस्य मालतीनं लक्ष्मीकान्तं सहकुटुम्बानां पच्चनवद्रस्य साईनाथनाम्यस्य माधवनं सहकुटुम्बानां कलांशवद्रस्य धर्मेन्द्रनाम्यस्य शोभानं हर्षद्रां हरिराधिकानं सहकुटुम्बानां पैडिपालवद्रस्य वरसकृष्णं वेङ्कटरमणं दुर्गालक्ष्मणाम्यस्य मणिकण्ठनाम्यस्य नागलक्ष्मणं सहकुटुम्बानां मार्कण्डेयवद्रस्य श्रीनिवासनाम्यस्य मालतीनं लक्ष्मीकान्तं दितिकानं सहकुटुम्बानां बालकृष्णवद्रस्य वंशीकृष्णं ललितानाम्यस्य सहकुटुम्बानां व्यासपतिवद्रस्य पट्टाभिरामानन्द बालश्रेष्ठ रविकुमारनाम्यस्य लक्ष्मणादित्यरामनं सहकुटुम्बानां जयचन्द्रवद्रस्य नरसयनं ललितानाम्यस्य वरुणकुमारं धर्मनां च वन्दनानं सहकुटुम्बानां अक्षिन्द्रवद्रस्य सुब्रह्मण्यनाम्यस्य पल्लवीनां च नव्यश्रीनाम्यस्य साईचरणं सहकुटुम्बानां विनाकुलवद्रस्य श्रीनिवासं दिव्यानं च वरुणचन्द्रं सहकुटुम्बानां
चण्डीश्वरगोत्रस्य राष्ट्रकान्यस्य प्रेमरतनान्यस्य राहुलान्यस्य राकेशस्य चन्द्रवनन्यस्य निर्मलाकुमारं दिवाकरं सनितनन्तः कुटुम्बानां बसवेश्वरगोत्रस्य रमेश कुमारान्यस्य सुभादानन्द कार्तिक सुभादानन्दस्य कार्तिकनन्तः कुटुम्बानां मधुरगोत्रस्य कृष्णयानंस निर्मलन शिवानंद कुटुंबन मातिका गोत्रस्य आदित्यनंस निहारकानंद कुटुंबन जयगोलगोत्रस्य श्रीधरेड्डंस्य प्रसन्नलक्ष्मणंस संतोष जयश्रीडंस कुटुंब सोलगोत्रस्य महेंद्र यादवनंस्य कुमारायनंस्य स्नेहानंद ऐश्वर्यनंस मनुष्य मल्लिकार्जुन पद्मानंद कुटुंब कौशिकगोत्र सलोकुमार संगीत कुमारनंस हिमानंद प्रियांशुनंस कुटुंबन श्रीवाचगोत्रस्य सूर्यकुमारं शशानंस्य महाजन संदीपनंस कुटुंबन सनातनगोत्रस्य बालायनंजना बाबुनंस्य आनंदनंस्य सौजन्यं धनुषलक्ष्मण ओंकारलक्ष्मण कुटुंबानां वेदगोत्रस्य रामकृष्णनंस्य ललितन श्रीधरलक्ष्मणस्य श्रीलक्ष्मण वनपुरनंसः कुटुंबानां आर्यगोपालगोत्रस्य वेंकटस्वामिनंस्य भद्रान्तरंस्य नित्यश्रीनाम्यस्य आयतन संयमनंस्य वेंकप्पनंसः कुटुंबानां आनन्दगोत्रस्य रतननंस्य राजेश्वरनंसः कुटुंबानां नक्षत्रगोत्रस्य नरसिंहरावनंस्य स्वप्ननंस्य लक्ष्मीकान्तनंस्य हेमंतराम्यस्य लक्ष्मणं साईशरदानंदः कुटुंबानां सनातनगोत्रस्य बालायनजना बाबुनंस्य आनन्दराम्यस्य सौजन्यनंस्य तनुश्रीलक्ष्मण ओंकारलक्ष्मणः कुटुंबानां वेङ्कटेश्वरगोत्रस्य वेङ्कटरेड्डं श्रीदेवीनंस मंगजानंदः कुटुंबं देशलगोत्रस्य राघवेश्वररावनंस रमादेवीनंस रविकृष्ण जयादेवीनं धन्यनागशेषणंसः कुटुंबं देशलगोत्रस्य राघवेश्वर रवादेवीनंस्य रविकृष्णनंस जयदेवीनं धन्यनागशेषणंसः कुटुंबानां नवनीचक्रगोत्रस्य वेणुमाधवनंस्य मोहिनीशंकरानंस्य नित्यसायिनं जयत्रसायिनंसः कुटुंबानां आन्ध्रगोत्रस्य श्रीनिवासनंस्य मन्दिरानंस्य साईकृष्णं सखिलानंसः कुटुंबानां काशवटेश्वरस्य निखिलनं तनुषनंसः कुटुंबानां पारपलगोत्रस्य महेन्द्रेड्डं गीतानंदशिखरेड्डंसः कुटुंबं चण्डोलगोत्रस्य रवीनानंस्य राधिकानंस्य अविनाशनंस्य विलासंना लक्ष्मीनंसः कुटुंबानां शिवगोत्रस्य शंकरराजनंस्य शैलजानंस्य ओंकारं शिवानंसः कुटुंबानां कुणिकलगोत्रस्य वेङ्कटनारायणंस्य सतीशावजनं यदव श्रीनिवासंसः मोहिनीनंसः कुटुंबं पैडपालगोत्रस्य कोटवीर वेङ्कटसत्यनारायण श्रीलक्ष्मीनंसः साईदुर्गाप्रसन्न वेङ्कटजनंसः कुटुंबानां नागेश्वरगोत्रस्य श्रीनिवासनंस्य स्वातिराणीनंस्य इशिकानंस्य हर्षिकानंस्य सह कुटुंबानां सत्यकर्मलक्ष्मणस्य बाणप्रकाशं नागरेकानंस्य जोलाक्ष्मणीनंस्य पाण्डुनंस्य भाग्यनंसः कुटुंबानां अक्षन्दरगोत्रस्य भिक्षुवादिनं सत्यमानंस्य श्यामकुमारंस्य साईकुमारंस्य स्वाध्यायनंसः कुटुंबानां गार्गीगोत्रस्य श्रीनिवासरामस्य वसन्तनंस्य निहितनंस्य नित्यंसयनंसः कुटुंबानां घनापुरंगोत्रस्य सायुनंस्य लक्ष्मणंस्य हेमेन्द्रप्रसादनंस्य नन्दिनंस्य साईगिरिधरसङ्गीतनंसः कुटुंबानां औण्डिन्यगोत्रस्य पारिजातनंस्य वेङ्कटेशनंस्य मन्दिरानंस्य लक्ष्मीप्रसन्ननंसः कुटुंबानां श्रीभगवतात्मीया भगवतीत्यर्थम् आजस्संयास्य देवी पौष्मदेवता पूजां च करिष्ये ओं ध्यानम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमस्ते श्रीमात्रे नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थं नमस्कारं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः पुष्पान् समर्पयामि श्रीमात्रे नमः पुष्पं समर्पयामि यज्ञोपवीतार्थम् अक्षतं समर्पयामि यज्ञोपवीतं परमं पवित्रं ददाति सहस्रं रक्त आयुष्यमभ्यं प्रतिमं च शुभ्रं यज्ञोपवीतं परमस्य यज्ञोपवीतार्थम् अक्षतं समर्पयामि श्रीमात्रे नमः अलङ्करणार्थं पुष्पं समर्पयामि सिंहासनस्य श्रेष्ठादित्यपुष्पादिवासिता पूता ब्रह्मपवित्रेण पूता सूर्यस्य रश्मिभिः मात्रे नमः नानाविध परिमलपत्रपुष्पपूजां करिष्ये ॐ ॐ ॐ प्रकृत्यै नमः विकृत्यै नमः विद्याय नमः श्रद्धाय नमः विभूत्यै नमः शरद्यै नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः ते नमः
स्वाहाय नमः सदाय नमः तदाय नमः कन्याय नमः तन्मयाय नमः लक्ष्मी नमः नित्यपुष्टाय नमावत्य नमः नित्य नमः नित्य नमः नित्याय नमः वसुधाय नमः वसुधारण्याय नमः कमलाय नमः अंताय नमः कामाक्षय नमः क्रोधसंभवाय नमः अनिर्वराय नमः बुद्धये नमः अनाघाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्त्याय नमः पुष्टये नमः दारिद्र्यनाशिन्ये नमः मेघपुष्करण्ये नमः शान्ताय नमः शुक्लमाल्याम्बराय नमः प्रिये नमः भास्करे नमः बिल्वनिलयाय नमः हरारोहाय नमः हर्षिण्ये नमः वसुन्धराय नमः उदाराङ्गाय नमः हरण्ये नमः हेममारण्ये नमः अनाथान्यगत्ये नमः सिद्धये नमः प्रेणसौम्याय नमः उपवेशनदानन्दाय नमः वरलक्ष्मे नमः वरप्रदाय नमः हिरण्यप्राकाराय नमः समुद्रतनयाय नमः जयाय नमः मंगलादेव्ये नमः विष्णुवक्षस्थलस्थिताय नमः नारायणसमाश्रिताय नमः दारिद्र्यसञ्चिन्ये नमः सर्वोपद्रवपारण्ये नमः नवदुर्गाय नमः महाकाल्ये नमः ब्रह्मविष्णुवात्मिकाय नमः जगालज्ञानसम्पन्नाय नमः भुवनेश्वर्ये नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः श्रीकृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दक्षिताय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः श्रीमात्रे नमः नानाविध परिमलपत्रपुष्पपूजां समर्पयामि धूपम् ओम मनस्तत्व वेदिके नमामि ओम भोग्माग्रापयामि साक्षात् दीपन्दस्य नैवेद्यम् ओं भोर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् वस्त्रणमसि ओजस्करं वरकरं दोमाज्यं ब्राह्मणः ताम्बूलम् विदक्रमे प्रतिभे मेजवेदान् क्षेत्राय विष्णुमनसेत सस्यन्द्रवाचोरस्य क्षीरयोजनाथ गौरोच्चदेवनदयमाचकारान् प्रेमाचरणः कर्पूरनीराजनम् समर्पयामि ओम अंतर्वशमं राजाधिराजाय प्रसेदाने नमो वै वै स्वानाय कृमहे तमें कामान् कामकामाय मष्टंगामे सर्वै श्रवणोत्तादुर्गुवेराय वै श्रवणाय महाराजाय नमः ओं तद्ब्रह्मा ओं तद्वायुः ओं तदात्मा ओं तत्सत्यम् ओं तत्सर्वम् ओं तत्परो नमः अंतश्चरति भूतेषु गुहायां विश्वमूर्तिशतं यज्ञस्तं वषट्कारस्वामिन्द्रस्वं रुद्रस्वं विष्णुत्वं ब्रह्मत्वं प्रदन्तपः भोज्योतिरसमृतं ब्रह्म भूर्भुवस्वरं ईशान सर्वविद्यामीश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो वेदोक्तसुवर्णदिव्यमन्त्रपुष्पमर्पयामि प्रदक्षिणं यानि कानि च पापानि जन्मान्तरकृतानि च तावदां प्रदक्षन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा
पापसंभवात्रहिमर्व्या देवा शरणागतवत्सरान्यदां शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षरक्षश्री आवाहि देवता वृक्षनमस्कार साष्टांगनमस्कार अपरानमस्कार पूजां समर्पयामि मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरपूजनं या देवी परिपूर्णमस्मिन् द्यावाहनादि षोडशोपचारपूजां समर्पयामि